परिवृतः कर्णिकोपरि सात्विकादित्रयान्विते तदुपरि अग्निमण्डलादिमण्डलत्रये ऋग्यजुस्सामाधर्वाङ्गिरसान्विते अनेककोटि सूर्यप्रकाश दिव्यसिंहासनस्योपरि प्रतिष्ठितस्य तेजो राशिभिः अखिल जगन्मातृश्रीभूनीलाभिः परिसेव्यमानस्य प्राच्यादिशानपर्यन्तं वासुदेवादिमूर्तिभिस्तेषां शक्तिभिः परिसेव्यमानस्य तद्बहिः आदिवराजाद्यक्तविद्येश्वरैः परिसेव्यमानस्य सुदर्शनादि दिव्यायुधधारभिः परिसेव्यमानस्य तद्बहिः अनन्तगरुड विश्वक्सेनादिनित्यैः परिसेव्यमानस्य द्वाराध्यक्षैः चण्डादिद्वारपालैः परिसेव्यमानस्य तद्बहिः इन्द्राद्यष्टलोकपालैः परिसेव्यमानस्य कुमुदाद्यष्टपार्षदेश्वरैः परिसेव्यमानस्य तद्बहिः परितः पञ्चकालपरायणैः भगवच्छेषकर्मनिष्ठैः सालोक्यादिपदस्थितैः नित्यतृप्तैः परिसेव्यमानस्य अखिल जगत्सृष्टिस्थितिसंहारकारणकर्तृभूतस्य वासुदेवस्य शङ्खचक्रगदाशार्ङ्गकृपाण पञ्चायुधधरस्य दिव्यरत्नखचितकेयूरहारनूपुरकौस्तुभमणिकुण्डलमण्डित श्रीदेवदेवस्य श्रीमन्नारायणदयावतीर्णकासारभूतमहदाक्वज भक्तिसार षडगोपकुलशेखर विष्णुचित्तभक्ताङ्घ्रिरेणु परकालादिदिव्यसूरिभिः आचार्य पंकजाक्षराममिश्रयामन गोष्ठे पूर्णवररङ्गकाञ्चे पूर्णादि ज्ञानसूरिभिः रामानुजादिस्वाचार्यवर्यैः भृगपुलस्य पुलः क्रतुमरेचि दक्षाङ्गेरस अत्रिसंज्ञकैर्महर्षिभिः नवब्रह्मादिभिस्तूयमानस्य सनन्दन सनत्कुमार सनत्सुजात पराशर पुण्डरेक व्यासाम्बरेश बलिरुक्माङ्गदार्जुन विभीषण हनुमद्गरुड शेष वाल्मीक्यादि परम भागवते संस्तूयमानस्य कटाक्षमात्र संजनित सहस्राक्षादि विजय विभव विलासायाः लोकजनन्याः कमलालयायाः कमल सलील संवाहित मृदुचरण कमलस्य श्रीमन्नारायणस्य अव्याहत दिव्याज्ञया प्रवर्तमानस्य विष्णु दिव्य नाभे कमल संभूतस्य सकल जगत्सृष्टुः परार्थद्वय जीविनः चतुर्मुख ब्रह्मणः प्रथम परार्थानन्तरे द्वितीय परार्धे पंचाशताधिवर्षे प्रथम मासे प्रथम पक्षे प्रथमे खनि द्वितीय यामे तृतीय मुहूर्ते त्रयोदश घटिकायां प्रथम प्राणायाम काले नामधेयेन्द्र समये पार्थिवानंत कूर्म श्वेत वराह सावित्री मनु ब्रह्म प्रलयाख्य सप्तकल्पानां मध्ये वेदवाराह कल्पे स्वायंभव स्वारोजुष उत्तमताम सरीवत चाक्षुष वैवस्वत सूर्याग्निधर्म ब्रह्म रुद्रकाच्य भौच्य चतुर्दश मन्वन्तराणामन्तरे तेषु सप्तमे वैवस्वतमन्वन्तरे तत्रैक सप्तति महायुगानां सप्तविंशति गते विंशतितम महायुगे कृतत्रेतद्वापर युगेषु गतेषु द्वात्रिंशत् सहस्रान्वित चतुर्लक्ष संख्याब्दे वर्तमाने कलियुगे युधिष्ठिर विक्रमार्क शालिवाहन विजयाभिनन्दन नृपनागार्जुन शकानां मध्ये शालिवाहन शके अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री प्रभवादे षष्टि संवत्सराणां मध्ये पराभव नाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे शुक्लपक्षे श्रीरामनवम्यां शुभतिथौ भृगुवासरे पुनर्वसु नक्षत्रे शुभकरण एवं गुण विशेषण विशिष्टायाम् एवं विशिष्टे शुभेभ्युदय मुहूर्ते अंता కూడా ఒక్కసారి మమ అని స్మరించండి. మమ యజమానస్య జన్మ ప్రభృతి బాల్య కౌమార యవ్వన వార్ధకేషు ज्ञानाज्ञानतो मनोवाक्काय कर्मकृत वृत्तावृत्त प्रकीर्णकाक्रांत समस्त दुरितक्षय द्वारा वालुकाभिः सप्तऋषि मंडल पर्यन्तं कृतराशेर्सहस्रावसाने एकैक वालुकापकर्षक्रमेण सर्वराश्यपकर्षण संमित काले तिलैः सूर्यमण्डल पर्यन्तं कृतराशेर्वर्षसहस्रावसाने एकैक तिलापकर्षक्रमेण सर्वराश्यपकर्षण संमित काले यवैश्चन्द्रमण्डल पर्यन्तं कृतराशेर्वर्षसहस्रावसाने एकैक यवापकर्षक्रमेण सर्वराश्यपकर्षण संमित शतकव्यूति संमितगोलोमभिर्ध्रुव मंडल पर्यन्तं कृतराशेर्वर्षसहस्रावसाने एकैक गोलोमापकर्षक्रमेण सर्वराश्यपकर्षण संमित काले त्रिगुणिताग्निष्टोमातिरात्रवाजपेय पौण्डरीकादिशतकृत पुण्यफलावाप्त्यर्थम् श्री विष्णुलोके अंता ఒక మారు చెప్పండి మయా సహా దశ పూర్వేష దశాపరేష మద్వంశ్యాన సర్వేష పితॄణా నరకాత్ ఉత్తీర్య
శాశ్వత శాశ్వత శ్రీ విష్ణులోక శ్రీవిష్ణులోక నిత్య నిత్య నివాస నివాస సిద్ధ్యర్థం సిద్ధ్యర్థం లోక కళ్యాణార్థం లోక కళ్యాణార్థం సాలంకృత సాలంకృత సహిరణ్యోదక హిరణ్యోదక కన్యాదానం కన్యాదానం కరిష్యే కరిష్యే సుగంధ కుసుమాక్షత నూతన వస్త్రాదిభిరలంకృత్య హిరణ్యగర్భగితి మంత్రేణ కుశపుష్పాక్షత సహితం హిరణ్యఫలోదకం గృహీత్వా ఓం హిరణ్యగర్భः సమవర్తదాగ్రే భూతస్య జాతః పతిరేక ఆసీత్ రాధారముదే మాం కస్మై దేవాయ హవిషా విధేమ అతః కన్యాదానమంత్రాः కన్యాం కనక సంపన్నాం కనకాభరణేర్యుత దాస్యామి విష్ణవే తుభ్యం విష్ణు